ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्धाचमनीयं समर्पयामि नीराजनम् सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भगवदनयदास्ते अमृतत्वाय देवसे जाताञ्जनिष्ठमाणाञ्च अमृते सत्ये प्रतिष्ठिता गोपायार्तमन्नरहायते दोषे नमस्करोमि हर हर नमः पार्वती पतये हर हर महादेव महाराज की जय गणपति स्वामी की जय हरि ओम राजाधिराजाय प्रसन्न साहिनी नमो श्रवणाय गुरुमहे कामकामाय मह्यो कामेश्वरो वै श्रवणाय ददातु वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरुर्नमः अंतश्चरति भूतेषु गुहायां विश्वमूर्तिषु वैज्ञस्त्वं वशत्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः प्रजापतिर्सोमृतं ब्रह्मभूर्भुवस्सु वरो अभेदं विष्णवे चरुन्निर्वपते वै विष्णुः ततः प्रतिष्ठते विष्णवे स्वाहा यज्ञाय स्वाहा स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुलक्ष्मी च धीमहि लक्ष्मीः प्रचोदयात् विद्महे वक्रतुण्डाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि दुर्गः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि ब्रह्म प्रचोदयात् वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि वाणी प्रचोदयात् नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि दन्तिः प्रचोदयात् वासुदेवाय विद्महे सीतावल्लभाय धीमहि रामचन्द्र प्रचोदयात् जनकात्मजाय विद्महे रामपत्नी च धीमहि सीता प्रचोदयात् अंजनसुताय विद्महे अंजनसुताय विद्महे आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् दाशरथाय विद्महे रामानुजाय धीमहि तन्नो लक्ष्मणः प्रचोदयात् मन्युराजाय विद्महे तापसपुत्राय धीमहि प्रचोदयात् यो वेदान्तः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः महेश्वरदासांजनेय स्वामी देवता सहित श्री शंकराचार्य गणपति स्वामिने नमो नमः पादारविन्दयोः वेदोक्त दिव्य सुवर्ण मंत्र पुष्पं समर्पयामि हरि ओम यानि कानि च पापानि जन्मान् प्रकृतानि जातानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे बाबो हम्बावकर्म हम्बावर्तमानं भवनादाहिमानि कृपया देव शरणागतवत्सलां यथा जगन्नाथ त्वमेव शरणम् अस्मात् कारुण्यभावेन रक्ष रक्ष गणाभिराम नमस्कारां समर्पयामि हरि ओम चक्रमाख्या